गोपस्वामी गोकुलेन्द्र गोवर्धन वरप्रदा नन्दादि गोकुलत्राता दाता दारिद्र्य भञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागर सिन्धुजः गजगामी गजोद्धारी कामी काम कळानिधिः कळङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलम्बरो देवो अळिदुर्मदमर्दनः सहस्राक्ष पुरीभेत्ता महामारि विनाशनः शिवः शिवतमो भेत्ता बळाराति प्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापति हृदारधीः। श्रीपति श्रीनिधिः श्रीमान् मापति प्रतिराजः वृन्दपतिः कुलग्रामी भामि ब्रह्म सनातनः रेवती रमणो राम चञ्चलाश्चरुलोचनः रामा।